पुंडरीकाक्ष उल्टा पिन दिल ना पेन দাও তা ঠিক পিন। भाग्य ठीक पिन तुझे सर्वरी नमाव्यतो। ओम श्री विष्णू ओम पुंडरीकाक्ष प्राणे ओम आलं लक्षात सर्वसृष्टिनवहं देवदूते ओम श्रीमङ्गलहरितं पुंडरीकाक्ष सर्वः सृष्टि नमः सृष्टि देवदूते ओम ह्रीं श्रीं क्लीं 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 दत्तकल्यकस्य वस्य त्राणे नमः विष्णुलै कल्लै देवस्य त्राणे नमः मंगलहरि एतं नमः पुंडरीकाक्ष त्राणे नमः विष्णुः श्री विष्णु नमः ओम ह्रीं श्रीं क्लीं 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 कल्लै कल्लै कस्य वस्य त्राणे नमः मंगललक्ष्मी मंगलहरितं पुंडरीकाक्ष देवदूते सर्वायतं सर्वसृष्टि नमः मंगललक्ष्मी मंगलहरि पुंडरीकाक्ष देवासुते सर्वदूते सर्वसृष्टि नमः ओम ह्रीं क्लीं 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 संकल्पकालकार्यारम्भयतं देवदूते सर्वसृष्टि नमागतः नमः नमः ओम नागशिवत्राणयतं नमः श्रीमङ्गले श्रीमङ्गलहरितं पुंडरीकाक्ष देवदूते सर्वसृष्टि ओम ह्रीं क्लीं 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 दत्तकल्यकस्य वस्य त्राणे गायत्री छन्दस्य तं संकल्प ओम ह्रीं क्लीं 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 अग्निकार्यारम्भे देवाभूते सर्वः मङ्गल सर्वः हरितं पुंडरीकाक्ष देवः दूते त्राणे नमः विष्णु भगवतो वासुदेवाय नमः ओम ह्रीं क्लीं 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 पुण्यकर्ताय तं नमः स्वाहा तं नमः स्वाहा तं नमः स्वाहा ଆଉ ହେଇଯିବ। ଓम ସର୍ବମଙ୍ଗଲେ ସର୍ବ ନମଃ ବିଷ୍ଣୁ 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 ସର୍ବାଭୂତେ ଓମ୍ ହ୍ରୀଂ କ୍ରୀଂ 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 କଲ୍ଲକାସ୍ୟ ବତ୍ସः ତ୍ରାଣ ନମଃ ବିଷ୍ଣୁ ବିଷ୍ଣୁ ସର୍ବ ବିଷ୍ଣୁ ସର୍ବ। ଆଜି ସକାଳେ ଫୋନ କରିଥିଲେ ତମ ନମ୍ବର ନା ତଦ୍କଲ୍ଲକସ୍ୟ ବତ୍ସः ତ୍ରାଣେ ନମଃ ବିଷ୍ଣୁ ନମଃ ଭଗବତେ ଶ୍ରୀମଙ୍ଗଳହରି ओम दण्डकलिकाय तं नमः स्वाहा तं नमः स्वाहा ॐ भद्रकलिकाय तं नमः स्वाहा तं नमः स्वाहा ॐ दण्डकलिकाय तं नमः स्वाहा तं नमः। ओके गाइस, तो यहाँ पूजा ख़त्म होने के बाद मैंने ये पूजा किया हुआ है, साड़ी पहन लिया है। अब अगर आपको मेरा चैनल अच्छा लगा हो तो मेरे चैनल को लाइक, कमेंट एंड सब्सक्राइब कर दीजिए।